वागर्थाविव सम्पृक्तौ वागर्थ प्रतिपत्तये जगतः पितरौ वन्दे पार्वती परमेश्वरौ पार्वती परमेश्वरौ। गतासु कक्षासु अस्माभिः पठितं यत् राजा दिलीपः वसिष्ठाश्रमं प्राप्नोति। तत्र प्राप्य वसिष्ठं निवेदयति, मम राज्ये भवतः आशीर्वादात् सर्वं कुशलं वर्तते। राज्यं तस्य सप्ताङ्गानि यानि वर्तन्ते तानि सर्वाणि कुशलानि, किन्तु यदि सर्वं कुशलम् अस्ति चेत् अहं किमर्थम् आगतोऽस्मि तस्य कारणं निवेदयन् सः वदति, तव पुत्रवध्वाम् अदृष्टसदृशप्रजम् अहम् एतावता न दृष्टवान् इति कृत्वा पुत्रहीनशैल्यं मम हृदये मम मनसि वर्तते। यद्यपि मम अपरा पत्नी भूमिः सद्वीपा वर्तते, रत्नसूः वर्तते, रत्नानि प्रसूयति सा, किन्तु तथापि सा मेदिनी मह्यं न अवति न प्रीणाति इति कृत्वा अस्माभिः अधीतं यस्तनकक्षायां, तथापि सः एवमेव कारणं स्वस्य एव कारणं न निवेदयति। सः वदति, मम पितरः ये स्वर्गे भवन्ति अथवा पितृलोके सन्ति ते अपि प्रकामभुजः न, ते आकण्ठभोजनं न, किन्तु यथेष्टभोजनं ते न कुर्वन्ति। स्वधाग्रहणतत्पराः ते, किन्तु पिण्डविच्छेददर्शिनः ते प्रकामभुजः न भवन्ति। They don't become trypt, they just collect swadha and they put it for future. That is how he wants to explain. That was said in 66th shloka. Thereafter we saw in 67, even my pitaras don't drink water. If they drink, while drinking, their ushna swasaihi nishwasaihi jalam kaboshnam bhavati. It becomes little warm, and that kind of water they drink. Up to 67 I think we had seen, right? एवमेव एतत् पठितमासीत् खलु जलविषयकं। पुनः एकवारं तस्य अर्थं पठित्वा अग्रे सरामः। मत्परं दुर्लभं मत्वा, आफ्टर् मी दुर्लभं भविष्यति इति मत्वा, जलमपि दुर्लभं भविष्यति इति मत्वा, पयः पूर्वैः निश्वासैः कवोष्णम् उपभुज्यते। कवोष्णं जलम् अस्माभिः दृष्टं, यस्तने पठितम्। अस्तु, कवोष्णं नाम कोष्णं, कवोष्णं, मन्दोष्णं, कदुष्णम् इति शब्दाः उच्यन्ते। मन्द उष्णं, किञ्चित् किञ्चित्, लिटल वार्म, that kind of water they drink. अधुना अग्रे किं वदति? अग्रे वदति, अहं यज्ञादिकं करोमि, नाम पितृऋणं तु अहं पारयामि, तत्सर्वं करोमि। क्षम्यतां, देवऋणं यद्वर्तते तद् ऋणम् अहं निर्वर्तयामि, किन्तु पितृलोकम् अहं न कर्तुं पारयामि, पितृऋणम् अहं साधितुं न पारयामि इति कृत्वा तस्य खेदः सः एवं वदति, सोऽहमिज्जा विशुद्धात्मा प्रजालोपनिमीलितः प्रकाशश्च लोकालोकैवाचलः। सम्यक् उपमा अत्र प्रदीयते। सः वदति, इज्जा विशुद्धात्मा, इज्जा नाम यज्ञादिकं सर्वं, यज्ञेन यः विशुद्धः जातः सः आत्मा। इज्जा विशुद्धात्मा इति तस्य अर्थः। नाम किं? यज्ञादिकेन यः पवित्रः अभूत् इत्यर्थः। सोल विच इज प्यूरिफाइड बाय परफॉर्मेंस ऑफ सैक्रिफाइसेस, इज्जा विशुद्धात्मा।
प्रजालोपनिमीलितः, किन्तु प्रजालोपनिमीलितः, निमीलितः नाम तत्र प्रजायाः कृते प्रजायाः लोपाभावात् तत्र पितृऋणं सः साधितुं न पारयति, न समर्थः। अग्रे गत्वा विच्छेदः, पिण्डविच्छेदः भविष्यति इति कृत्वा सः चिन्तयति, तस्मिन् विषये किञ्चित् चिन्तनं तस्य वर्तते इति कृत्वा सः अहं, one who has performed yajna etc, but one who will not be able to give pinda etc, so that kind of aham lokaloka achalah iva prakashascha aprakashascha. So there is a पर्वत इज कॉल्ड लोकालोक पर्वत। सो उनके एक साइड में क्या रहता है, हमेशा डार्कनेस रहता है और दूसरी साइड में प्रकाश रहता है। अभी मैं यज्ञ आदि करने से देवऋण से मुक्त होता हूँ, इसलिए मैं प्रकाश स्वरूप हूँ, आनंदित हूँ, ऐसा अर्थ लीजिएगा। और अप्रकाश का अर्थ मैं हमेशा दुखी रहता हूँ। किस कारण? क्योंकि मैं आगे जाकर के अपने पितरों के लिए कुछ दे नहीं पाऊंगा। तो मैं तो आनंदी हूँ, क्यों? मैंने देवऋण चुका दिया है, लेकिन मैं अभी तक पितृऋण चुका नहीं पा रहा हूँ, इसलिए अप्रकाश, आई एम दुखी। सो दैट काइंड ऑफ द मीनिंग इज, लेट्स सी व्हाट मल्लिनाथ से। इज्जा यागः, इज्जा नाम यागः, यागस्य कृते यज्ञः, यागः, इज्जा इति शब्दः प्रयुज्यते। तया इज्जया, तया नाम इज्जया, इज्जया नाम किं? यागेन विशुद्धः आत्मा, विशुद्धचेतनः, विशुद्धजीवः, विशुद्धान्तःकरणम् इति अर्थः कर्तुं शक्यते। इज्जया यस्य अन्तःकरणं शुद्धं जातं तादृशः पुरुषः उच्यते इज्जा विशुद्धात्मा। One who got purified by performing यज्ञ, याग अथवा इज्जा। ओके, प्रजालोपेन संतति अभावेन, अग्रिमः शब्दः कः? प्रजालोपनिमीलितः नाम किं? प्रजालोपेन, प्रजालोपेन संतति अभावेन निमीलितः, निमीलितः कृतनिमीलिनः, यत् करिष्यते अग्रे गत्वा पिंडदान इत्यादिकं प्रजया एव क्रियते खलु, पुत्रेण एव क्रियते, तस्य निमीलनं भविष्यति, न करिष्यते अग्रे गत्वा इति कृत्वा लोकश्च अलोकश्च अत्र स्तः। न अत्र किमपि त्यक्तं मया। कृतनिमीलिनः प्रजालोपनिमीलितः सः अहं, लोक्यते इति लोकः, न लोक्यते इति अलोकः। लोक्यते नाम जिसको देखा जाता है उसको लोक बोलते हैं, न लोक्यते इति अलोकः। लोकश्च अलोकश्च स्तः इति, लोकश्चासौ अलोकश्च इति वा उभयत्र समस्तपदं द्वन्द्व अपि कर्तुं शक्यः अथवा कर्मधारयः अपि कर्तुं शक्यः। लोकालोकः इत्यस्य अर्थः। चक्रवालः, लोकालोकः इति पर्वतविशेषः, तस्य अपरः नाम वर्तते चक्रवालः। चक्रवाल अचलः इव, तत् अचलः इव, लोकालोकः अचलः इव अहम् अस्मि। प्रकाशते इति प्रकाशश्च देवऋण विमोचनात् प्रकाशः। अहं प्रकाश इव, कस्मात्? देवऋणं संधि कार्यं कुर्मश्चेत् देव प्लस ऋणम इट बिकम्स अर, देवऋणम, है कि नहीं? देवऋण विमोचनात्, देवऋणं मया, देवऋणात् अहं विमुक्तः अस्मि, विमोचनं कृतं, किन्तु न प्रकाशते, अहं न प्रकाशे। कस्मात्? पितॄणाम् अविमोचनात्, पितॄणाम् अविमोचनात् नाम पितॄन् अहम् एतावता मुक्तं न करवान्, अथवा अहं मुक्तः नास्मि पितॄणात् इत्यर्थः। ओके, लोकालोक विषये पर्वत विशेषः वर्तते, कुत्र वर्तते अथवा कः वस्तुतः पर्वतः अहं न जाने। यदि भवन्तः कश्चन, भवत्सु कश्चन जानाति चेत् वदन्तु। लोकालोकः श्रुतं वा पूर्वं कदापि, अथवा लोकचक्रवालः इति किमपि अस्ति वा? न श्रुतं खलु?
which is the lighted on one side and dark on other. That is called prakam. Loka lokah api antah surya prakashat bahistamo vyaptya cha prakashah aprakashascha. Oh, अत्र किंचित एवं उच्यते पर्वतः कीदृशः बहिर्भागः अंतर्भागः इति भागद्वयम् बहिर्भागः स प्रकाशते कः सूर्यः पर्वतस्य बहिर्भागं प्रकाशते किंतु अंतर्भागे तु अंधकारः एव तथा अहं बहिस्थात् अहं प्रसन्नः भामि किंतु अंत मम हृदये किं दुःखमेव वर्तते इति कृत्वा अपरः भावः अस्माभिः निष्कासयितुं शक्यते। ऊपर ऊपर तो बहुत प्रसन्न दिख रहे राजा, लेकिन अंतःकरण में जो शल्य है वो कोई देख नहीं पा रहा है। ऐसा प्रकाश और अप्रकाश का अर्थ कर सकते हैं। अस्तु, अग्रिमः श्लोकः सरलं वर्तते अधुना सर्वम्। लोकान्तरसुखं पुण्यं तपोदान समुद्भवं संतति शुद्ध वंशाहि परत्रेह च शर्मणे। अपरं लोकं यदा गच्छामः अपरेषु लोकेषु तत्र किम् उपयोगी भवति इति प्रश्नः भवति खलु। चेत् तत्र उपयोगी किं तपोदान समुद्भवं पुण्यं। यदि स्वर्गलोके गच्छामः स्वर्गलोके कस्य आवश्यकता भवति जीवनार्थं, तत्रापि जीवः एव गच्छति, सः तत्र दीर्घकालं यावत् जीवति। किंतु स्वर्गे यदि पुण्यं नास्ति चेत् ते प्रक्षिपन्ति। नवमे अध्याये गीतायाम् उच्यते खलु क्षीणे पुण्ये पुण्ये क्षीणे सति सति सप्तम्याः प्रयोगः। पुण्ये क्षीणे सति मर्त्यलोकं विशन्ति विशन्ति जीवाः जीवाः पुनः मर्त्यलोकं विशन्ति। अस्तु, तदेव अत्र कारणं पुण्यकारणं भवति। यावत् पुण्यं तावत् स्वर्गे, यदा पुण्यनाशः पुनः अधः पतनं। तदेव उच्यते लोकान्तरसुखं पुण्यं कस्मात् उद्भूतं तपोदान उद्भूतम् अथवा समुद्भूतं। किन्तु स्वर्गलोके खलु तत् आनन्दाय। अस्मिन् लोके किम्? अस्मिन् लोके उच्यते सन्तति शुद्ध वंशाहि। यदि शुद्ध वंशा सन्ततिः वर्तते, शुद्ध वंशा कन्या अथवा पुत्रः वर्तते चेत् परत्र इह च शर्मणे सुखाय भवति। अत्रापि आनन्दः परत्रः अपि आनन्दः। अयं सिद्धान्तः ये गृहस्थाश्रमिणां कृते पुत्रजन्मः अतीव पुत्रजन्मः भवतु वा पुत्रीजन्मः। अत्र पुत्रजन्मेन पुत्री अपि स्वीक्रियते। समासः अस्ति इति कृत्वा तथा वदामि। यथा पुत्रः वदामि पुत्री अपि तत्र आगच्छति इति मनसि निधाय भवन्तः चिन्तनं कुर्युः। नो चेत् तत्र फिर से पुरुषों का समर्थन करते, ऐसा नहीं होना चाहिए। ठीक है, समासः वर्तते तादृशः एकशेष समास। माता च पिता च पितरौ इति दृष्टं खलु, तद्वत् अत्रापि पुत्रश्च पुत्री च पुत्रौ। तेन अत्र पुत्र शब्देन पुत्री अपि स्वीकर्तव्या। हाँ, तो इसका सुंदर विवेचन देते हैं मल्लिनाथ जी भी। लोकांतर सुखम अस्य अन्वयं पश्यामः। तपोदान समुद्भवं पुण्यं लोकांतर सुखम लोकांतर सुखाय उपयोगी भवति। किम? अत्र यत् तपः क्रियते, यत् दानं क्रियते, तत्सर्वम् अपि स्वर्गं प्रति लोक अंतर, अंतर नाम अपरः, लोकांतर नाम अपरः लोकः। कः लोकः? परलोकः। परलोकः स्वर्गलोकः सुखाय भवति। किंतु शुद्ध वंशा संततिः अत्र नाम इह, परत्र च, परत्र नाम परलोके, इह नाम इह लोके, मर्त्यलोके मृत्युलोके शर्मणे भवति सुखाय भवति इत्यर्थः। समुद्भवति अस्मात् इति समुद्भवः। समुद्भव इत्य शब्दस्य कः अर्थः? कारणं, कॉज। कस्मात् उद्भवति? किम् उद्भवति? पुण्यम् उद्भवति। पुण्यस्य कारणं किम्? पुण्यस्य उद्भवस्थानं किम्? उच्यते तपो दान समुद्भवम्।
तपोदाने समुद्भवः यस्य तपसा अथवा तपोभिः दाने दानेन उद्भवः यस्य भवति तत् किं तत्समुद्भवं पुण्यं तेन पुण्येन किं भवति तल्लोकान्तरे परलोके सुखं सुखकरं भवति परलोकः अपि सुखायते कदा यदा पुण्यं तत्र वर्तते तदा इति कृत्वा तपः आत्मबोधे खलु तपोभिक्षीणपापानां क्षान्तानां वीतरागिणाम् इति उच्यते तपोभिः यैः पापानि क्षितानि कृतानि न्यूनीकृतानि अथवा तेषां नाशः एव कृतः पापं नास्ति इति कृत्वा यत् साधु व्यापारः क्रियते साधुक्रियाः क्रियन्ते तया क्रियया पुण्यं समुद्भवति उद्भवति इत्यर्थः दानेन दानमपि तेभ्यः दातव्यः ये पात्रिणः सन्ति पात्रं देशे काले च पात्रे च यद्दानं दीयते तद्दानं सात्विकदानम् इति उच्यते गीतायाम् उच्यते देशे काले च पात्रे च दीयते अनुपकारिणे अनुपकारिणे देशं दृष्ट्वा कालं दृष्ट्वा पात्रविशेषं दृष्ट्वा यदि दानं दीयते पश्यन्तु सात्विकदानस्य व्याख्या एव सा भवद्भिः सह नाम पुनः मम धनं यद् अहं धनं दास्यामि तस्य धनस्य पुनः प्रत्यार्पणं करिष्यति इति चिन्तनमपि मनसि न आयाति चेत् तत् सात्विकदानं मतलब वो मुझे वापस देगा ऐसी भावना यदि मन में रख करके दान दे रहे तो वो दान नहीं कहलाएगा अस्तु तपोदाने समुद्भव पुण्य समुद्भवं पुण्यम् अस्तु किन्तु अस्मिन् लोके किं वयं तु अत्र स्मः परलोकः केन दृष्टः इति कदाचित् चार्वाकाः ये भवन्ति ते वदन्ति परलोकः नास्ति एव यः लोक एव स्वर्गः मरणम् एव मोक्षः अपवर्गः चेत् कथम् उच्यते अस्मिन् लोके इह लोके लोकान्तरसुखं शुद्धवंशे भवाः शुद्धवंशा सन्ततिः इति अर्थः सन्ततिः वंशा कस्मिन् वंशा शुद्धवंशा या जाता सा सन्तति हि परत्र नाम परलोके स्वर्गलोके भवेत् पितृलोके भवेत् इह च अस्मिन् लोके च किं शर्मणे इति चतुर्थी विभक्ति एकवचनं वर्तते तस्य प्रतिशब्दः वर्तते सुखाय भवति इत्यर्थः शर्मशात् सुखानि च शर्मशात् सुखानि च इति अमरः अमरकोशः भवति इति शेषः भवति इति क्रियापदं तत्र उपयोक्तव्यं स्थापनीयम् इत्यर्थः सरलः वर्तते किं दुःखं पुत्र नास्ति दुःखः शुद्धवंशस्थः पुत्रः अस्ति चेत् मम सुखाय भविष्यति इति तात्पर्यं तस्य अग्रिमः श्लोक तल्लोकान्तरे इज द परसवर्ण संधि किं तल्लोकान्तरे एक्चुअली कुत्र लोकान्तरे तल्लोकान्तरे इज द परसवर्ण संधि न उदाहरणं कुत्र आम् तोर्लि इत्यनेन पररूपं भवति तत् लोकान्तरे जहद् लक्षणा अजहल् लक्षणा तद्वद् अत्रापि तत् लोकान्तरे तल्लोकान्तरे इति रूपं भवति तोर्लि इति सूत्रेण भवति अस्तु तया हीनं विधातः मां कथं पश्यन्न दूयसे सिक्तं स्वयमिव स्नेहात् वन्ध्यमाश्रमवृक्षकम् अधुना सः गुरुं वदति भवान् मम दुःखं पश्यन् अपि न दूयसे दुःखं नानुभवति हे विधातः विधाता इति वदति भवान् तु ब्रह्मपुत्रः भवान् साक्षात् विधाता वर्तते ब्रह्मदेवस्य पुत्रः ब्रह्म यदि विधाता ब्रह्मदेवस्य पुत्रः अपि विधाता एव इति कृत्वा ओ कुलगुरो विधातः इति सम्बोधनमः हे विधातः साक्षात् अन्वयं पश्यामः हे विधातः तया हीनं कया हीनं गतसूत्रे किम् उक्तं सूत्रे नाम श्लोके किम् उक्तं
सन्ततिहीनः पुरुषः सुखाय न कल्पते। अहं सन्ततिविहीनः अस्मि खलु। यः सन्तति शुद्धवंशा सन्ततिं प्राप्नोति सः इह अपि सुखी भवति परत्रः अपि सुखी भवति इति उक्तं। किन्तु तया शुद्धवंशा सन्तत्या हीनः अहं, तया हीनं मां स्नेहात्, अधुना प्रेमवशात्, भवान् यथा आश्रमे स्थितानां वृक्षाणां लघुवृक्षाणां यथा सिक्तं सिंचनं करोति, सिंचनं कृत्वा वृक्षान् पालयति वर्धयति, किन्तु यदा वृक्षाः वर्धन्ते, यदा ते फलदातुं योग्याः भवन्ति, किन्तु यदा ते वन्द्याः जायन्ते, वन्द्यवृक्षाः भवन्ति, तद् वृक्षान् दृष्ट्वा यथा भवतः मनः दूयते, तथा किमर्थं मम दुःखं दृष्ट्वा, मम पुत्रहीनतां दृष्ट्वा भवतः अथवा भवान् कथं न दूयसे इति कुलगुरुं सः वदति। साधुशब्दः वर्तन्ते अत्र साधवः। तस्य मल्लिनाथं प्रति गच्छामः। मल्लिनाथः वदति, विधातः हे स्रष्टः, स्रष्टा इत्यस्य स्रष्टः इति संबोधनं। तया नाम सन्तत्या हीनम् अनपत्यं मां, सन्तत्या हीनः सन्ततिहीनः नाम कम् अनपत्यः, तस्य द्विवचनं द्वितीया विभक्ति प्रयुज्यते। मां सन्ततिहीनम् अनपत्यं स्नेहात्, स्नेहात् प्रेम्णा, स्वयं एव सिक्तं, भवान् एव, you used to or you have sprinkled those you have watered them, स्वयं सिक्तं केन जलसेकेन वर्धितं, जलसिंचनेन वर्धितं। यदि वृक्षविशेषं वन्ध्यं नाम अफलं भवति, वन्द्यः अफलः अवकेशि च इति अमरः। वन्द्यः अफलः अवकेशि, अवकेशि अपि तथैव अर्थः। आश्रमस्य वृक्षकं, पुनः पश्यन्तु, वृक्ष इति शब्दः वृक्षकम् इति उच्यते। कस्मात्? कः इति प्रत्ययः लघ्वार्थे उपयुज्यते। पूर्वमेव अस्माभिः पठितम्। आश्रमकन्याः किं कुर्वन्ति स्म? जस्ट बालक राइट? हाँ, बालकवत्। यथा आश्रमकन्या वृक्ष आलवालं जलं सिंचयित्वा दूरं तिष्ठन्ति स्म इति उदाहरणम् अस्माभिः पूर्वं कालिदासेन उक्तं। तत्र वृक्षकम् इत्यस्य प्रतिशब्दं मल्लिनाथेन दत्तः अपि। कस्मिन् अर्थे कः प्रत्ययः भवति एतत् सर्वं दृष्टम् इति कृत्वा अस्मिन् व्याख्याने सः न वदति किमपि। साक्षात् वृक्षकं भवद्भिः अधीतं, भवन्तः स्मरन्ति अपि खलु इति कृत्वा तस्य व्याख्यानं नास्ति। आश्रमस्य वृक्षकं नाम किम्? आश्रमपोतं वृक्षपोतम् इव पश्यन् कथं न दूयसे, कथं न परितप्यसे, विधातः इत्यनेन समर्थः अपि उपेक्षसे इति गम्यते। भवान् तु विधाता वर्तते, किन्तु मम दुःखं दृष्ट्वा तन् निवारयितुं न प्रयते इति कृत्वा मम मनसि दुःखं वर्तते। पुनः कः संबोधनं किं? विधाता खलु इति कृत्वा भवतः there is a big connection. You can directly go to Vidhata and let him know that I don't have a son and I want it, so do something for me, like that. वशीला बोलते हैं, जिसका वशीला मराठी में एक वाक्य बोला जाता है, जिसका ज्याचा वशीला त्याचं कुत्र अपि काशीला, त्याचं कुत्र सुद्धा काशीला जातं। मतलब जिनके पास वशीला रहता है, जिनका वशीला रहता है ना, उसका कुत्ता भी काशी में चला जाता है दर्शन के लिए। तो ऐसा है। तो आप तो स्वयं ब्रह्मदेव के पुत्र हो, मानस पुत्र हो, आपके वशीले से मुझे पुत्र प्राप्ति हो जाएगी, ऐसा। ठीक है, आगे और भी अच्छा है। कथम सह स्वम उपमया निरूपयति पश्यामः। असह्यपीडं भगवन् नृणमत्यन्तमवेहि मे अरुतुन्दमिवालानम् अनिर्वाणस्य दन्तिनः
अरुतुन्दमिवालान मनिर्वाणस्य दन्तिनः। अधुना पुत्र प्राप्ति अभावात् अहम अतीव दुःखी अस्मि भगवन्। कीदृशः? हस्ति भवति, दन्ति भवति, दन्ति नाम हस्ति, गजः, गजः भवति। यदि तं गजं स्तंभं बध्नन्ति जनाः, तदा यथा सः हस्तिः दूयते, दुःखी भवति, तद्वत् तद् दन्तिवत् हस्तिवत् मम मनः अपि दूयते इति अर्थः। अन्वयं पश्यामः, भावार्थः कथितः। हे भगवान, हे भगवान, ओ भगवान, ओ माइटी वन, मे अन्त्यं ऋणम् अधुना कस्मात् अहं दूये, कस्मात् अहं दुःखी भवामि? यतो हि अन्त्यं यद् ऋणं भवति, ऋणं पितृऋणम् अन्तिमं ऋणं भवति, देवऋणं ऋषिऋणं यद् भवति। देवऋणं केन समाप्यते? देवपूजनादिना, जप आदिना, व्रतवैकल्यादिना। ऋषिऋणं केन? ऋषिऋणं सम्पादयितुं, तस्मात् निवर्तयितुं वयं सर्वदा एव शास्त्राभ्यासं कुर्मश्चेत् ऋषिऋणात् मुक्तो भवामः इति कृत्वा भवन्तः अपि मोक्षन्ते, मुक्तं भविष्यन्ति। शास्त्र अध्ययनं यद्भवति तत् ऋषिऋणात् मुक्तं करोति। अतः यः कोऽपि शास्त्राध्ययनं करोति, अथवा वयं साक्षात् शास्त्राध्ययनं न कर्तुं पारयामश्चेत् अन्यान् प्रेरयामः। तान् पुरुषान् भवेद् वा बालकान् भवेद् वा तान् प्रवृत्तयामः, तेषां प्रवृत्तिर्कुर्मः शास्त्राध्ययने। तत् एकं कार्यम्। एकं वयं साक्षात् कर्तुं शक्नुमः शास्त्राध्ययनं, यदि तन्न कर्तुं पारयामश्चेत् अन्यान् प्रेरयामः। तेषां कृते यद् आवश्यकं सर्वं वयं कर्तुं शक्नुमः। ऋषिऋणात् मुक्तो भविष्यामः। So you are saying that supposing I'm not able to do all that Shastra Adhyayana, then through others I can do it. Is that what you said? You have to do something for others so they can study, and if you are doing something for them, obviously you are going to get some part of that, in the sense पुण्यम you are going to get। और शास्त्र के लिए यदि आप कुछ कर रहे हो तो ऑब्वियसली आप मुक्त होंगे, उस ऋण से मुक्त होंगे। तो जो आपके देश में, जो आपके प्रदेश में शास्त्राध्ययन कर रहे हैं, उनको यदि आपकी धन की आवश्यकता हो या कुछ अन्न वगैरह जो भी लगता हो, वो आपको करना चाहिए, है ना। मतलब जिनको शक्य है उन्होंने तो करना चाहिए। ठीक है, देवऋण से तो आप कर ही रहे हैं, पूजा कर रहे हैं, पादुका पूजा चलती रहती है, शास्त्राध्ययन भी चलता है, मिशन में हो आप, जो भी है। तीसरा ऋण है पितृऋण। अहम दिलीपः तदेव वदति, अहम पितृऋणात् मुक्तः भवितुम् इच्छामि, किन्तु पुत्रः एव नास्ति इति कृत्वा मम मनसि महान् खेदः वर्तते। अनिर्वाणस्य, अनिर्वाणः अस्नातस्य नाम किं? येन स्नानं न कृतं। सः कः? हस्तिनः अधुना उपमा दीयते। यः हस्तिः, यः स्नातुम् इच्छति किन्तु अनिर्वाणः वर्तते, सः बद्धः अस्ति खलु इति कृत्वा स्नानं न कर्तुं पारयति। अरुमुदं सॉरी, अत्र तुदम् इति भवेत्, तत्र टाइपो वर्तते, अहं परिवर्तयिष्यामि। आलानम् इव असह्यपीडम् अवेहि। अहं कीदृशो भवामि? अहम् आलानं बद्धं हस्तिनम् अथवा दन्तिनम् इव पीडां सहामि, सहे, पीडां सहे। असह्य पीडम अवेहि, मुझको कैसा जानो? अवेहि नाम यू शुड अंडरस्टैंड। व्हाट अंडरस्टैंड? असह्य पीडम माम। अहम कीदृशो अस्मि? अहम असह्य पीडः अस्मि। तादृशं माम असह्य पीडम अवेहि। That is the meaning. Let's see what Mallinatha say. So very simple meaning. Because of Pitruruna, I am suffering from lot of pida, and you should try to understand how I am suffering. Like
a hasti, a gaja, an elephant, one who is what tied to the alanam, a big piercing, stamba iti stamba vishesha. Alanam नाम स्तंभ विशेष यत्र हस्तिनम बध्नन्ति जनाः, या हाथी को बांधा जाता है उसको आलानम बोलते हैं। तो वो जितना दुखी उस हाथी को करता है वैसा ही असह्य पीड़ा, वैसे ही असह्य पीड़ा मुझे हो रही है। हे भगवान, ओ भगवत, मैं मम अंत्य ऋण पैतृक ऋणम, पितरों का जो ऋण है उसको पैतृक ऋणम बोलते हैं। पैतृकम अथवा ऋणम, पैतृकम ऐसा शब्द यूज करेंगे तो भी चलेगा, अथवा पितृ ऋणम इति समस्तपदम अपि कर्तुम शक्यम। अनिर्वाणस्य मज्जन रहितस्य, हाथी के लिए स्नान बहुत रोचक रहता है। बिना नहाए हाथी रह नहीं सकता, ऐसा कहा जाता है। उनको नहाना ही नहाना होता है। मज्जन रहितस्य इदम तो विशेषणम, निर्वाण रहितस्य ये विशेषण है। किसका? हाथी का विशेषण है। निर्वाणम नाम किम? निर्वाणस्य बहवः अर्थाः। बौद्ध दर्शने निर्वाणस्य अर्थः भवति निर्वृत्ति मोक्षः इति अर्थः भवति। किन्तु अत्र कः अर्थः क्रियते? मज्जनम। कस्मात् आनीतः यः अर्थः उच्यते? निर्वाणं निर्वृत्तौ मोक्षे विनाशे गजमज्जने। अत्र कः अर्थः स्वीक्रियते? गजमज्जने। अत्र विनाशः अथवा मोक्षः अथवा निर्वृतः वा इति अर्थः न क्रियते। अत्र गजमज्जनम्। अगजमज्जनं नाम किं? यः हस्ति वर्तते येन मज्जनं न कृतम् इति अर्थः। दन्तिनः गजस्य। अरूः नाम मर्म तुदति, हृदये वेदना भवति। वेदना नाम यः स्नाति तादृशः हस्ति तुदति, दुःखम् अनुभवति। अरुन्तुदं मर्मस्पृक्। अरुं नाम हृदयं, मर्म। तुदं नाम यत् पीडां प्रददाति तदुच्यते मर्मस्पृक्। मर्मस्पृक्, that which causes unbearable pain, that is called मर्मस्पृक्। अस्तु, अरुन्तुदम् इति स्पष्टं खलु। अरु नाम मर्मस्थानं, तुदं नाम यत् दुःखं प्रददाति। आलानम्, आलान इति शब्दः आसीत्। आलान इत्यस्य बन्धनस्तम्भः इव। आलानं नाम बन्धस्तम्भः, यत्र हस्ति इत्यादिकं बध्नन्ति अथवा बध्नाति लोकः। असह्याः सोढुम् अशक्याः पीड़ा दुःखम यस्मिन् तत्, जो सहन करने के लिए योग्य नहीं है और सहन नहीं की जाती, ऐसी पीड़ा मुझे हो रही है। असह्य पीड़म अवेहि, ऐसा मुझे जानो। दुस्सह दुःख जनकम विद्धि इति उच्यते। ऋणम देवस्य यागेन ऋषीणाम दान कर्मणा। ओ अच्छा, यहाँ ऐसा दिया है, ऋण देवस्य यागेन, देवस्य ऋणम यागेन निर्वर्तते परिव्रजेत। दूर से कैसे जाए? याग करो, देव ऋण से मुक्त हो जाओगे, जप आदि याग, ठीक है। ऋषिणाम दान कर्मणा, ऋषियों का जो ऋण है कैसे, उनसे निवृत्ति कैसे होगी? बोलते हैं दानेन इति, अतः दानमपि आवश्यकम्। संतत्या पितृलोकानां, पितृलोकानां यद् ऋणं भवति तद्ऋणं कथं निवृत्तं कुर्मः? संतत्या इति कृत्वा उपदेशः वर्तते साक्षात् श्रुतिं मातः। कः उपदेशः? तन्तुः मा व्यवच्छेत्सीः, तैत्तरीय उपनिषदि वर्तते खलु। प्रजातन्तुं मा व्यवच्छेत्सीः, प्रजातन्तु यः भवति तस्य छेदनं मा कुरु इति अर्थः।
न करोतु इति कृत्वा वदन्ति। यदि सन्यासं स्वीकर्तुं न पारयति प्रजातन्तुं मा छेत्सि, छेदनं मा कुरु इति। तत्र कदाचित् श्लोके मन्त्रे कदाचित् शब्दाः भिन्नाः भवेयुः, किन्तु यत् स्मरामि तद् वदामि। अस्तु, सन्तत्या पितृलोकानां शोधयित्वा परिव्रजेत्। एतत् सर्वं कार्यं कृत्वा यागं कृत्वा दानं दत्वा अथवा सन्ततिप्रदाय परिव्रजेत्, सन्यासम् अथवा किं तृतीयाश्रमं यद् भवति तत् स्वीकर्तुं मनुष्यः पारे। अग्रिमम्, हाँ, त्वदधीना सर्वः सिद्धयः भवन्ति इति कृत्वा भवान् एव किमपि कारयतु, करोतु इति साक्षात् आज्ञापयति गुरुं राजा दिलीपः, प्रेम्णा आज्ञापयति। तस्मान्मुच्चे यथा तात संविधातुं तथार्हसि, इक्ष्वाकूणां दुराप्यर्थे त्वदधीना हि सिद्धयः। भवान् किं कर्तुं न पारयति, सर्वं करिष्यति। इक्ष्वाकूणां दुरापे अर्थे, यदा संकटकालः भवति कुत्र इक्ष्वाकूणां वंशे त्वद् अधीना एव सिद्धयः भवन्ति इति कृत्वा तस्मात्, दैट्स व्हाई मुच्चे अहम, आई शैल बी फ्री फ्रॉम दिस सफरिंग, यथा स्यात्, यथा अहम भवामि, यथा मुक्तः भवामि, तथा संविधातुम अर्हसि, डू समथिंग फ्रॉम which I will be released from this kind of dukkham. That is the idea. See how अन्वय goes. हे तात, तात शब्द नाम सौम्य यः कश्चन बालकः भवति तस्य कृते अपि उपयुज्यते। ये वृद्धाः, वयोवृद्धाः, तपोवृद्धाः, तेषां कृते अपि तात इति शब्दः प्रयुज्यते। हे तात, तस्मात्, दैट्स व्हाई, मुच्चे अहम मुच्चे, आई शैल बी फ्री, तथा संविधातुम अर्हति, यथा अहम मुक्तः स्याम, जिस कर्म से मैं मुक्त हो जाऊं ऐसा कुछ करिएगा, इसी प्रार्थना है। तथा संविधातुम अर्हसि, डू समथिंग सो दैट आई विल बी रिलीज फ्रॉम दिस सफरिंग। कारण ही नाम कारणम, यस्मात्, सिंस इक्ष्वाकूणां दुरापे अर्थे सिद्धयः त्वद् अधीना भवन्ति, बिकॉज वॉट एवर you know, Ikshvaku Vamshiyaha, if they are suffering, so you always do something and you release us from those kind of durapa. So that's why all the siddhis belongs to you. You use any siddhi and release us from this dukkham. He tata tasmat, tasmat nama kasmat, paitrukat runat, pitru runat, यथा मुच्चे हे मुक्तो भविष्यामि, तथा, दैट वे संविधातुम कर्तुम अर्हसि, संविधातुम नाम कर्तुम अर्हसि, हि यस्मात्, सिंस, कारणात्, इक्ष्वाकूनां, इक्ष्वाकु वंशानां तत् राजत्वात्, तत्र कथं तद् रूपं भवति तदेव उक्तं, दुरापे, दुष्प्राप्ये अर्थे, ओ अत्र दुरापे इत्यस्य दुष्प्राप्ये